विश्वं विष्णुर्वषत्कारो भूत भव्य भवत्प्रभूः भूतकृत् भूतभृद् भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च योगो नेता ಪ್ರಧಾನ ಪುರುಷೇವರ ನಾರಸಿಂಹವುಮೇಶರುಷೋತ್ತ ಶಿವಸ್ತು ಭೂತಾಧಿರ್ ನಿಧಿರವ್ಯಯ ಸಂಭವೋ ಭಾವನೋ ಭರ್ತ ಪ್ರಭವ ಪ್ರಭುರೀಶ್ವರ ಸ್ವಯಂಭು ಶಂಭುರಾಧಿತ್ಯಕ್ಷ ಮಹಾಸ್ವನಾ ಅನಾ इदनो, दाता विदाता, दातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टस्तविष्टस्तविरोध्रुवः अग्राह्य शाश्वतकृष्णो लोहिताक्षप्रतर्दनः प्रभूत त्रिकगुब्धामा पवित्रं मङ्गलं परम् ಈಶಾನ ಪ್ರಾಣದ ಪ್ರಾಣೋ ಜ್ಯೇಷ್ಠ ಶೇಷ್ಠ ಪ್ರಜಾಪತಿ ಹಿರಣ್ಯಗರ್ಭೋ ಭೂಗರ್ಭೋ ಮಾಧವೋ ಮಧುಸೂದನ ಈಶ್ವರೋ ವಿಕ್ರಮಿ ದನ್ವಿ ಮೇಧಾವೀ ವಿಕ್ರಮ ಕ್ರಮ ಅನುತ್ತಮರದರ್ಶ ಕೃತಿರಾತ್ಮವಾನ್ ಸುರೇಶ ಶರಣಂ ಶರ್ಮ ವಿಶ್ವರೆತ ಪ್ರಜಾಭವ ह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अज सर्वेश्वर सिद्धः सिद्धिः सर्वादिरच्युतः ऋषाकपि रमेयात्मा सर्वयोगविनिसृतः वसुमनाः सत्यः समात्मा सम्मितः समः अमोघ पुण्डरीकाक्षो ऋषकर्मा ऋषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनि, शुचिश्रवाः अमृतः शाश्वतः स्थाणुः परारोहो महातपाः सर्वगः सर्वविद्भानुः विश्वक्सेनो जनार्दनः वेदो वेदविद् अव्याङ्गो वेदाङ्गो वेदविद कविः लोकाध्यक्षः सुराध्यक्षो चतुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंशतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयोजिता पुनर्वसुः उपेन्द्रो वामनः वामनप्रांशुः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहसर्गो धृतात्मा यमः वेद्यो वैद्यः सदायोगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्वितिः अनिर्देशवपुः श्रीमान् अमेयात्मा महाद्रीदृक् महेश्वासो महिर्भर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्दाता सन्धिमां स्थिरः अजो दुर्मर्षणशास्ता विश्रुतात्मा गुरुर, सत्य गुरुर्गुरुत्तमो सत्य निमिषो अनिमिष निमिषोऽनिमिषस्रग्वि वाचस्पति हृदारदीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्षसहस्रपात् ಆವರ್ತನೋ ಯುವ ಸಂಪ್ರಮರ್ದನ ಅಹ ಸಂವರ್ತಕೋ ವನ್ಹಿರ್ ಅನಿಲೋ ಧರಣೀಧರ ಸುಪ್ರಸಾದ ಪ್ರಸನ್ನಾತ್ಮ ವಿಶ್ವದೃಕ್ ವಿಶ್ವುಗ್ ವಿಭು ಸತ್ಕರ್ತ ಸತ್ಕೃತ ಸಾಧು ಜನ್ಹುರ್ನಾರಾಯಣೋ ನರ ಅಸಂಖ್ಯೇ ಅಪ್ರಮೇತ್ಮ ವಿಶಿಷ್ಟಶಿಷ್ಟುಚಿ ಸಿದ್ಧಾರ್ಥ ಸಿದ್ಧಿದ ಸಿದ್ಧಿ ಸಾಧನ ಋಷಾಹಿ ಋಷೋ ವಿಷ್ಣುರ್ಷಪರ್ವ ಋಷೋದರ ವರ್ಧನೋ ವರ್ಧಮ್ಚ ವಿವಿಕ್ತುತಿಗರ ಸುಭುಜೋ ದುರ್ಧರೋವೀ ಮಹೇಂದ್ರೋ ವಸುಧೋ ವಸುಹ ನೈಕರು ಬೃಹದ್ರೂಪ ಶಿಪಿವಿಷ್ಟ ಪ್ರಕಾಶನ ಓಜಸ್ತೆಜೋ ಋತಿಧರ ಪ್ರಕಾಶಾತ್ಮ ಪ್ರತಾಪನ ಹೃದ್ಧಸ್ಪಷ್ಟಾಕ್ಷರೋ ಮಂತ್ರಶು ಚಂದ್ರಾಶು ಭಾಸ್ಕರಜಿತಿ ಅಮೃತ ಉದ್ಭವೋ ಭಾನು ಶಶಬಿಂದು ಸುರೇಶ್ವರ ಔಷಧಂ ಜಿಗತ ಸೇತು ಸತ್ಯಧರ್ಮ ಪರಾಕ್ರಮ ಭೂತಭವ್ಯಭನಪಾವನೋ ಅನಲ ಕಾ ಕಾಮತ್ಕಾಂತ ಕಾಮಪ್ರದ ಪ್ರಭು ಯುಗಾಧೀಕೃತ್ ಯುಗಾವರ್ತೋ ನೈಕ ಮಾಹಾಶನ ಅದೃಶ್ಯೋ ವ್ಯಕ್ತರು ಸಹಸ್ರಜಿತ್ ಅನಂತಜಿತ್ ಇಷ್ಟ ಅವಿಷ್ಟ ಶಿಷ್ಟೇಷ್ಟಿಖಂಡಿ ನಹುಶೋ ವೃಷ ಕ್ರೋಧ ಕ್ರೋಧಕೃತ್ಕರ್ತ ವಿಶ್ವಾಹುರ್ಮೀಧರ ಅಚ್ಯುತ ಪ್ರತಿತ ಪ್ರಾಣ ಪ್ರಾಣದೋ ವಾಸವಾನುಜ ಅಪಂ ನಿಧಿರ್ಧಿಷ್ಠಾನ ಅಪ್ರಮರ್ಥ ಸ್ಕಂದದರೋ ಸ್ಕಂದೋದೂರ್ಯೋ ವರದೋ ವಾಯುವಾಹನ ವಾಸುದೇವೋ ಬೃಹದ್ಭಾನುರ್ ಆದಿ ಪುರಂದರ ಅಶೋಕಸ್ತಸ್ತಃ ಶೂರಶೌರಿ ಜನೇಶ್ವರ ಅನುಕೂಲ ಶತರ್ತಃ ಪದ್ಮಿ ಪದ್ಮಭೇಕ್ಷಣ ಪದ್ಮನಾಭೋ ಅರವಿಂದಾಕ್ಷ ಪದ್ಮಗರ್ಭಃ ಶರೀರವೃದ ಮಹದ್ದೇರ್ ಹೃದ್ಧೋ ರುದ್ಧಾತ್ಮ ಮಹಾಕ್ಷೋ ಗರುಡಧ್ವಚ ಅತುಲೋ ಭೀಮ ಸಾಮಯಜ್ಞೋವಿಲಕ್ಷಣಲಕ್ಷಣ್ಯೋ ಲಕ್ಷ್ಮೀವಾನ್ ಸೀಕ್ಷ ರೋಹಿ ಮಾ हेतुर् दामोदरस्सह महीधरो महाभागो वेगवान् अमिताशणः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परमस्पष्टः तुष्टः ಪುಷ್ಟಸುಭೇಕ್ಷಣ ರಮೋ ವಿರಮೋ ವಿರತ ಮಾರ್ಗೋ ನೇಯೋ ನಯೋನ ವೀರಶಕ್ತಿಮೇ ವಿ ವೈಕುಂಠಪುರುಷಃ ಪ್ರಾಣ ಪ್ರಾಣದ ಪ್ರಣವೃತು ಹಿರಣ್ಯಗರ್ಭಶ್ನ ವ್ಯಾಪ್ತ ವಾಯದೊಕ್ಷ ಋತುಸುದರ್ಶನಕಾಲ परमेष्टि परिग्रहः उग्रस्संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महादनः अणिर्विण्णः स्थभिष्टोभूः धर्मयूपो महामघः नक्षत्रनेमिर्नक्षत्रि क्षमक्षामः यज्ञयुज्यो महेज्यश्च क्रतुःसत्रं सुतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रत सुमुखः सूक्ष्मः सुघोष सुखदः सुहृद् मनोहरो जितक्रोधो वीरबाहुर्विदारणः सवशो व्यापी ನೈಕಾತ್ಮ ನೈಕರ್ಮಕೃತ್ ವತ್ಸರೋ ವತ್ಸಲೋ ವತ್ಸಿ ರತ್ನಗರ್ಭೋ ಧನೆಶ್ವರ ಧರ್ಮಕೃಧರ್ಮಿ ಸದಸತ್ ಕ್ಷರಮಕ್ಷರಂ ಅಭಿಜ್ಞಾತ ಸಹಸ್ರಾಂಶು ವಿಧಾತೃತಲಕ್ಷಣ ವಸ್ತಿಮಿ ಸದ್ವಸ್ಥ ಸಿಂಹೋ ಭೂತಮೇಶ್ವರ ಆದಿವೋ ಮಹಾದೇವ ದೇವೋ ದೇವೃದ್ಗುರು उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूता भृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोऽमृतपः सोमः पुरुजित्पुरुषत्तमः विनयो जयः सत्यसन्धो दाशार्ह पतिः जीवो मुकुन्दो अमितविक्रमः अम्बोनिधिरनन्तात्मा महोदधि क्षयोऽन्तकः अजो महार्ह स्वाभाव्यो चितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्म त्रिविक्रमः महर्षिकपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो ಗೋವಿಂದನಕಾಂಗದಿ ಗುಹ್ಯೋ ಗಭೀರೋ ಗಹನೋ ಗುಪ್ತಶ್ಚಕ್ರ ಗದರ ವೇದಸ್ವಾಂಗೋ ಅಜಿತಕೃಷ್ಣೋ ದೃಢಸಂಕರ್ಷಣ್ಯು ವರುಣೋ ವಾರುಣೋ ವೃಕ್ಷ ಪುಷ್ಕರಾಕ್ಷ ಮಹಾನಃ ಭಗವಾನ್ ಬಗಃ ಆನಂದಿ ವನಮ ಹಲಯುಧ आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुदन्व खण्डपरशुर्दारुणो द्रविणप्रदः दिवसृक् सर्वदृग्व्यासो वाचस्पति लयोनिजः त्रिसामस्तामगस्तामा निर्वाणं भेषजम्बिषक् संन्यासकृत् क्षमःशान्तो निष्ठाशान्तिर्परायणं शुभाङ्गः शान्तिधस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता ऋषभाक्षो ऋषप्रियः अनिर्वर्ती निवृतात्मा संक्षेप्ता क्षेमकृजिवः श्रीवत्स वक्षा श्रीवासः वरः श्रीदः श्रीधः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधरश्रीकरश्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा अविधेयात्मा सत्कीर्तिश्चिन्नसंशयः उदीर्ण सर्वतश्चक्षुः रणीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोक शोकनाशनः अर्चिष्मान अर्चितकुम्भो विशुद्धात्मा विशोदनः अप्रतिरतः प्रद्युन्मो अमितविक्रमः कालनेमि निहावीरः शौरि शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहाहरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्यवपुः विष्णुर्वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्मब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाकृत् महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं सुतिस्तोता रणप्रियः पूर्णःपुरहिता पुण्यः पुण्यकीर्तिरणमयः मनोजवः स्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो सद्गतिः सत्कृतिः सद्गतिसत्कृतिस्सत्ता सद्भूतिर्सत्परायणः शूरसेनो यदुश्रेष्ठः ಸನ್ನಿವಾಸ ಸಂನಿ ಸುಮನ ಭೂತವಾಸುೇವ ಸರ್ವಾಸು ನಿಲಯೋನರ್ಪ ದರ್ಪದೋ ದೃಪ್ತ ದುರ್ಧರೋ ತಾಪಾರ ವಿಶ್ವೂರ್ತಿಹಮೂರ್ತಿರ್ದೀಪ್ತಮೂರ್ತಿ ರಮೂರ್ತಿಮನ್ ಅನೇಕಮೂರ್ತಿವ್ಯಕ್ತಃ ಶತಮೂರ್ತಿ ಸವಕ್ಕ किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो घृताशी रचलश्चलः अमानि मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजोधन्यः सत्यमेधा दरादरः तेजो तेजोवृषो धृतिधरः सर्वशस्त्राभृताम्बरः प्रग्रहो निग्रहो व्याघ्रो नैकशृङ्गो हृदाग्रजः चतुर्मूर्तिर्चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर चतुर्भावः चतुर्वेदविदेकपात् समावर्तो अनिवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो ದುರ್ಗೋ ದುರಾವಾಸೋ ದುರಾರಿಹ ಶುಭಾಂಗೋ ಲೋಕಸಾರಂಗ ಸುತಂತ ತಂತ್ರವರ್ಧನ ಇಂದ್ರಕರ್ಮ ಮಹಾಕರ್ಮ ಕೃತಕರ್ಮ ಕೃತ ಉದ್ಭವ ಸುಂದರ ಸುಂದರ ರತ್ನನಾಭಸುಲೋಚನ ಅರ್ಕೋ ವಜಸನಶೃಂಗಿ ಜಯಂತ ಸರ್ವರ್ವೀಯೀ सुवर्णबिन्दु रक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो अनिलः अमृतांशो अमृतवपुः अम्रुता सर्वज्ञो सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः नेग्रो ಕೌದುಂಬರೋ ಅಶ್ವಥ ಚಾಣೂರಾಂಧ್ರ ನಿಷೂದನ ಸಹಸ್ರಾಚಿ ಸಪ್ತಜಿ ಸಪ್ತೈದ ಸಪ್ತವಾಹನ ಅಮೂರ್ತಿಗೋಚಿತ್ಯೋ ಭಯಕೃತ್ ಭಯನಾಶಣ ಅಣುರ್ಬೃಹತ್ ಕೃಶಸ್ಥೂಲೋ ಗುಣಭೃ ನಿರ್ಗುಣೋ ಮಹಾನ್ ಅದೃತ ಅಧೃತ ಪ್ರಾಗ್ವಾಂಶೋ ವಂಶವರ್ಧನ ಬಾರಭೃತ್ ಕಥಿ ಯೋಗೀ ಯೋಗೀಶ सर्वकामदः आश्रमः शमनक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसहो नियन्ता नियमो अनयम अयमः सत्ववान् सात्विकसत्यः सत्यधर्मः परायणः अभिप्रायः प्रिया ओर्हः प्रियकृत्प्रीतिवर्धनः ವಿಹಾಯಸ ಗತಿೋತಿ ಸುರಚಿರ್ ಹುತೃಗ್ವಿಭು ರವಿಚನ ಸೂರ್ಯ ಸವಿತ ರವಿಲೋಚನ ಅನಂತೋ ಹುತೃಗ್ಭೋಕ್ತ ಸುಖದೋ ನೈಗ್ರಜೋ ಅಗ್ರಜ ಅನಿರ್ವಿಣ ಸರ್ಷಿ ಲೋಕಾಧಿಷ್ಟಾನಮದ್ಭುತಃ ಸನಾತನತ್ತಯ स्वस्ति स्वस्ति स्वस्तिदः स्वस्तिकृत्स्वस्ति स्वस्तिभुक् स्वस्तिदक्षिणः अरौद्रः कुण्डलीचक्री विक्रम्यूर्जितशासनः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो वरः विद्वत्तमो पीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतीः पुण्य दुःस्वप्ननाशनः ವೀರ ರಕ್ಷಣಸಂತು ಜೀವನ ಪರ್ಯವಸ್ಥಿ ಅನಂತರು ಅನಂತಶ್ರೀ ಜಿತಮನ್ಯುಭಾಪ ಚತುರ ಗಭೀರಾತ್ಮ ವಿಧಿಶೋ ವ್ಯಾಧಿಶೋದಿಶಃ ಅನಾರ್ಪೂರ್ಭುವೋ ಲಕ್ಷ್ಮೀ ಸುಬೀರೋ ರುಚಿರಂಗದ ಜನನೋ ಜನಜನ್ಮದಿರ್ ಭೀಮೋ ಭೀಮಪರಾಕ್ರಮ ಆಧಾರನಿಲಯೋದ पुष्पहासः प्रजागरः उद्वगः सत्त्वताचारः प्राणदः प्रणवःपणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्ममृत्यो जरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः एग्ना यज्ञभृत् ಯಜ್ಞದ ಯಿ ಯಜ್ಞುಗ್ ಯಾಂತಕೃತ್ ಯಗ್ಯ ಅನ್ನಮನ್ನದೇ ಆತ್ಮೋನಿ ಸ್ವಯಂ ಜಾತೋ ವೈಕಾನೀ ನಂದನ ಸ್ರಷ್ಟಾ ಕ್ಷಿತೀಶ್ ಪಾಪನಾಶಣ ಶಂಕಭೃಂದಕೀಚಕ್ರೀ ಶಂಗದನ್ವಾ ಗದಾಧರ ರಥಾ ರಕ್ಷ್ಯಹಾಯುಧ ಸರ್ವ್ರಹಣಾಯಯುಧವೋಂ ನಮ ವನಮೀಗದೀಶಿ ಶಂಕೀಚಕ್ರೀಚನಂದಕೀ ಶ್ರೀಮನ್ನಾರಾಯಣೋ ವಿಷ್ಣು ವಾಸುದೇವೋಿರಕ್ಷ ವನಮೀಗದೀಶಿ ಶಂಕೀಚಕ್ರೀಚನಂದಕೀ ಶ್ರೀಮನ್ನಾರಾಯಣೋ ವಿಷ್ಣುರ್ವಾದೇವೋಕ್ಷ ವನಮೀಗದೀಶಿ ಶಂಕೀಚಕ್ರೀಚನಂದಕೀ ಶ್ರೀಮನ್ನಾರಾಯಣೋ ವಿಷ್ಣು ವಾಸುದೇವೋಕ್ಷ ಶ್ರೀ ವಾಸುದೇವೋ ಅಭಿರಕ್ಷತು ಓಂ ಇತಿ ನಾರಾಯಣಾರ್ಪಣಮಸ್ತು